प्रहारेण स्वाहा वेगात् प्रमुत्पत्ति निवृत्ति निवृगारिण करप्रहारेण शिरश्चामरस्य पृथक् कृतं स्वाहा व्याजलावृक्षादिभिर्हरः तन्तवस्त्रैश्चैवकरानश्चरिपादित स्वाहा देवी गृहागदापादेश्चूर्णयामाजडोद्धतं भास्करं भिन्दिपालेन बाणैस्तां रन्ध्रधान्धकं स्वाहा चमुक्रमेण्यं जलधेम च महाहनं प्रणेत्राजत्रशूलेन दधान परमेश्वरी स्वाहा अनानस्याजनागायात्पादयामासरैशिरः दुर्धरं जो भोजरेन्येजमक्षयं स्वाहा एवं सञ्चयमाने दस्वसैन्ये महिषासुरः माहिषेरस्वरो मे त्रासयामासदाङ्गनान् स्वाहा चित्तन्द्रप्रहारेण भुरक्षेपैस्तथापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् स्वाहा शतपरान्नादेन भ्रमणेन शिशासुपगणेनान्यान् पादयामास भोजने स्वाहा चित्रप्रधानेकमभ्यधावतसोऽसुरः सिंहं हन्नु महादेव्याः कोपञ्चक्रेदुलोम्बिका स्वाहा गोपान् महावेयः प्रक्षन्नमहीनरः शृङ्गाभ्यां पर्वतानित्याश्चिक्षेपजननादित स्वाहा भ्रमणविकुलकामहेदस्य विधेनुदा लाङ्गूलेनाहदस्याभ्यधावयामास सर्वद स्वाहा भिन्नाश्च खण्डं खण्डनिजर्धनाः पादानिलास्ताश्चततो निवेदं नभरोदः स्वाहा ज्ञानोषधमात्माजमापदन्तं महासुरं दृष्ट्वा सा चण्डिका गोपन्दत्वधाय ददाकरोत् स्वाहा महासुरं तस्यादमहिदन्तो पंचोरपद्धो महावृते स्वाहा विराजरः हिरञ्जिलावत्पुरुषः निर्दर्श्यत स्वाहा छेदसायकैः कण्ठकचर्मनासात् भून्महावीर स्वाहा सिंहन्तं जगर्षजगद्विजा करिषदस्तु गणं देवी खड्गेन निरवृन्दत स्वाहा महासुरोभोजो माहिषम्बपराश्रितः तथैव क्षोभयामासत्रैलोक्यं स्वाहा वृद्धादिगन्माता चण्डिका पानमुत्तमं भवोवनं पुनश्चैव जहासारनुलोचना स्वाहा चण्डिकां प्रतिभूतरान् स्वाहा प्रहितांस्तेन चूर्णयन्ति सरोत्तरैः वाचनं मधोद्धोतमुखरागाकुलात्सलं स्वाहा स्वाहा అందరూ కూడా తేనె తీసుకోండి తేనె ఇచ్చారు తేనె తీసుకోండి అది ప్లాస్టిక్ వాటిలో కదా ఇస్తే కనుక ప్లాస్టిక్ వేసేయకండి అయ్యా తేనె ఒకటే వేయండి అవి పక్కన పెట్టండి తర్వాత తేనె వచ్చిందండి देवी त्रयी भगवती भवभावनाय वार्ताय सर्वजगतां परमार्थहन्त्री स्वाहा श्रीकैकभारिधरैककुलाधिवासागौरी त्वमेव शशोनिकृतप्रतिष्ठा स्वाहा बिम्बानुकारिकनगोत्तमकान्तिकान्तम् अत्युद्भुतं प्रभृतमात्रशा तथा विवक्त्रं विलोकदहतामहिराधुनेन स्वाहा परमा भवने पवाय सद्यो विनाशे सिकोपति कुलानि विद्यातमे तदधने वेदस्तमे धन्ये मङ्गलं सुविमलं महिलादुरस्य स्वाहा पदादरपदे धरानि देशां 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 सेन चसीदधर्मवर्गः धर्म्यास्तने प्रभृतात्मज भव्यराजेशां साभ्यदयिता भवते प्रसन्ना स्वाहा सकलानि सदैव कर्माण्यजागृतप्रजनं सुमते करोति स्वर्गं प्रयागुरुरो भवेत् सदा लोकत्रये भवतां प्रेमेण स्वाहा लोकान् प्रयान्दर्भवो बहिरस्त्रबोधाय छम्मदध्वनिदेशमभिदेन्द्रात्ते स्वाहा प्रधानिकरस्मरणैस्तदा
ग्रहीशूलाग्रकान्तिर्वहेन दृशोऽसुराणाम् जन्नागदा विलयं शमनिन्दखण्डयोग्यानन्दमविलोकयदास्तुते तत्स्वाहा वीर्यं च हन्द्रहृदेव पराक्रमाणां वैरस्वप्रकृतैव दया पर्यर्थं स्वाहा उपमा भवति ते शिवराक्रमस्य रूपं च चतुर्भुजकार्यविहारि पुत्र चित्ते प्रवासमनिष्ठरदानिष्ठात्मयेव देवपरदेव भवते स्वाहा नमस्ते स्वाहा ఇలా అందరూ కూడా పళ్ళెం తీసుకోండి. పళ్ళెం తీసుకుని శిరస్సు మీద ధరించండి. అందరూ కూడా ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. భద్రాయై రిజత ప్రణతాస్పద సాంగాయై సపరివారాయై సవాహనాయై సాయుధాయై సశక్తికాయై నాత్మికాయై శక్తిలక్ష్మీ దేవ్యై కాకవల్లేదలద్వయయుతాం సకుంకుమాక్షత పుష్పైరభ్యజ్యతాం సఘృతాం ఇమాం ఫలమహాహృదయం సమర్పయామి నమః స్వాహా. जय बोलो माता महाराज्ञी की. महालक्ष्मी परादेवत को, महावाराही परादेवत को. हर नमः पार्वती पतये हर हर महादेव. అందరూ కూడా ఒకసారి మనస్సులో మహాసరస్వతి అమ్మవారిని మనస్సులో ధ్యానం చేయండి. ఓం
तत्र भूतानि भूतानि दानम् एव लोभने स्वाहा लोके न्यामहे वयम् तात्मस्मानुभागक्षयितोरभजोवयम् स्वाहामानदम्बापतिशम्भवरविक्रमम् भरत्कण्डजलाभान् यत्रभूतान्तमञ्जत स्वाहा ऐश्वर्यमपदं प्राप्यते मत्परिग्रहात् एतद्बुद्ध्यात्मालोक्यमत्परिग्रहतां प्रजस्वाहा देवी गम्भीरां तस्मिदादिगौ दुर्गा भगवती भद्राये बन्धाद्यते स्वाहा त्रैलोक्याभिषेकं भवति शुम्भशापितादृगस्वाहा यो मे दर्पम्यवहति यो मे प्रतिफलो लोकेशमे भट्टाभविष्यति स्वाहा అయ్యా పర్వాన్నం పక్కన పెట్టేసేయండి. జామకాయలు ఉండేటువంటి పండ్లను ఇస్తారో తీసుకోండి, తల మీద పెట్టుకోండి.